IIT बॉम्बे मध्ये पद्मावती देवी मंदिरे अस्मि इदानीम्। अद्य पद्मावती देवी मंदिरे 37तन मंडल महोत्सव पूजा भवति। दिनद्वयस्य कार्यक्रमः एव अद्य आरभ्य श्वः सायङ्कालपर्यन्तं भविष्यति। 37th मंडल पूजा महोत्सवम् in IIT बॉम्बे पद्मावती देवी मंदिरम्। अहं गतवर्षे अपि एतस्य चलनचित्रीकरणं मुद्रणं कृतवान् एव। अद्य 24-अधिक-2000 वर्षस्य नवंबर मासस्य 30 दिनाङ्कः। अद्य आरभ्य प्रातःकाल आरभ्य श्वः डिसेम्बर् मासस्य 1 दिनाङ्क सायङ्कालपर्यन्तं घोषयात्रा, शोभायात्रा, पञ्चवाद्यं, मेलं सर्वं भविष्यति। तदनन्तरं कार्यक्रमस्य समापनं भविष्यति। पद्मावती देवी मन्दिरस्य विवरणम् अहं पूर्वमेव दत्तवान्। अत्र गणपति उपदेवः अस्ति। अनन्तरं शिव भगवतः कृते मन्दिरमस्ति। अत्र गणपतेः कृते प्रातःकाले विष्णु नम्बूदिरी कः इति अहं वदामि चेत् पवै श्री अय्यप्प विष्णुक्षेत्रस्य मेल्शान्तिः, मलयाळभाषायां मेल्शान्तिः वदन्ति इति मुख्य अर्चकः। सः आगत्य प्रातःकाले एव अत्र गणपतिहोमं कृतवान्। तदनन्तरम् इदानीं रुद्राभिषेकं प्रचलन् अस्ति शिवस्य कृते। तदपि विष्णु नम्बूदिरी महोदयः एव कुर्वन् अस्मि। इदानीं रुद्राभिषेकं प्रचलन् अस्ति। प्रातःकाले अत्र गणपतिपूजा इत्युक्ते गणपतिहोमम् अभवत्। गणपतिहोम अवशिष्टानि अत्र दृश्यते। प्रसादवितरणम् अभवत्। अत्र प्रतिवर्षम् अत्र दिनद्वयस्य कार्यक्रमस्य कृते उपरि पश्यतु अय्यप्पा मन्दिरनिर्माणं भवति। इत्युक्ते केवलं दिनद्वयस्य कृते एतादृशं सुन्दर मन्दिरम् अत्र ते निर्माणं कुर्वन्ति। एतत् सर्वं दिनद्वयस्य अनन्तरम् अत्र न भवति, केवलं तात्कालिकं टेम्पररी एव। पश्यतु कियत् सुन्दरं शबरिमला अय्यप्पा मन्दिरं यद् सन्निधाने अस्ति शबरिमलायाम् एतादृशं सम्यक् मन्दिरम् अत्र ते केवलं तात्कालिकरीत्या निर्माणं कृत्वा अत्र दिनद्वयस्य मण्डल
महोत्सवस्य आघोषं कुर्वन्तः सन्ति. अत्र तत्त्वमसि इति अपि लिखितम्. इत्युक्ते शबरिमला मन्दिरं यथा अस्ति तथा एव एतस्य तात्कालीनमन्दिरस्य निर्माणमपि पश्यतु कियत् सुन्दरमस्ति इति. एतस्य विवरणमहं पूर्वस्मिन् वर्षे कृतवान् एव. एतादृशं मन्दिरं प्रतिवर्षं ते निर्माणं कुर्वन्तः सन्ति. तदनन्तरम् एतस्य मन्दिरस्य डिस्माण्टिल् भवति. तदनन्तरं पुनः अग्रिमे वर्षे एकदिनस्य कार्यक्रममेव. एतत् सर्वं पुनः मन्दिरनिर्माणं केवलम् एकदिनस्य कार्यक्रमः एव. दिनद्वयस्य पूजानन्तरं पुनः तद् डिस्माण्टिल् कृत्वा तदनन्तरं ते संरक्षणं कुर्वन्तः सन्ति. नमस्कारः महोदय. नमस्कारः. So this is the 37th year puja in this temple, and you have been coming for how many years now? All the 37 All years. the 37 years. And this is a temporary तात्कालीन मन्दिरमेव. Temporary mandir. प्रतिवर्षं दिनद्वयस्य कृते एव. So this is the 37th year you are coming here. Yes. Oh, महोदय धन्यवादः. I was staying in IIT since 1972. Now I am staying outside IIT. Only that is the difference. But I come every year. For the puja. अस्तु महोदय धन्यवादः. नमस्कारः. ये जनाः न जानन्ति ते अवगच्छन्ति अपि न एतस्य मन्दिरं तात्कालीनमन्दिरमिति, टेम्पररी इति. एतादृशं सम्यक् रीत्या पर्फेक्ट् रीत्या मन्दिरनिर्माणम् अत्र कृतवन्तः. एषः इत्युक्ते राजेटन् महोदयः इदानीं यः मया सह सम्भाषणं कृतवान् सः उक्तवान् पूर्वं स्वामी इति एकः भक्तः आसीत् अत्र IIT मध्ये. सः एव मन्दिरनिर्माणस्य उत्तरदायित्वं स्वीकृतवान्. तदनन्तरम् इदानीं तु राजीवः एकः अस्ति इति. सः एव एतस्य मन्दिरस्य निर्माणकार्यं सर्वं कुर्वन् अस्ति. अत्र पश्यतु इदानीं नारायणीयं सम्पूर्णदिननारायणीयपारायणं भवति. नारायणीयपारायणस्य कृते अत्र सर्वं सज्जीकरणं मन्दिरकार्यकर्तारः कृतवन्तः. इदानीं जनाः अधिकाधिकं महिलाः एव आगत्य पूर्णं मेल्पत्तूर् भट्टत्तिरि महोदयः यद् ग्रन्थं लिखितवान् नारायणीयम् इत्युक्ते 8,000 श्लोकान् उपयुज्य सः पूर्णं भागवतरसमेव नारायणीयम् इति ग्रन्थे सः लिखितवान्. तदनन्तरं तस्य वादरोगनिवारणम् अभवत्. भगवतः साक्षात्कारः अभवत्. तदनन्तरं तस्य वादरोग निवारणम् अभवत्. सः पूर्ण आरोग्यवान् अभवत्. अतः जनाः यदि चिन्तयन्ति नारायणीयं यदि पारायणं कुर्वन्ति चेत् तेषामपि आयुरारोग्यसौख्यं भवेत् इति. अत्र मम पृष्ठभागे तात्कालिक अय्यप्पा मन्दिरस्य दृश्यम् इदानीमस्ति. इदानीं तु जनाः ये अत्र रुद्राभिषेकं कुर्वन्तः सन्ति तत्र गत्वा तत्र ते प्रार्थनां कुर्वन्तः सन्ति. नारायणस्य कृते नारायणीयपारायणस्य कृते सम्पूर्णदिन नारायणीयपारायणस्य कृते अत्र सज्जीकरणं कुर्वन्तः सन्ति. अन्यन्ते अस्मन्निरपन्तु सेनाः परिणो रुद्रस्य भेतिर्वृणत्वपरित्वेहस्य
ക്യാമറ നോക്കി തൊഴ. ക്യാമറാം ദൃഷ്ട്വാ നമസ്കാരം കരോതി ഇതി പ്രാർത്ഥയതു. किन्तु पूर्णं संस्कृतेन एव. नारायणीय पारायणस्य पूर्वे अत्र पूर्वम् अत्र विष्णु सहस्र नाम पारायणं भवति. तदनन्तरमेव नारायणीय पारायणम्. सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः. सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः. सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः. राजोवाच यया गुप्ता सहस्राक्षा सवाहाद्रिकुसैनिकान् क्रीडन्निव विनिर्दित्याथुलोक्या बुभुजे श्रियं भगवंस्तन्नमाख्याहि वर्म नारायणात्मकं गदादधायिनः शत्रुञ्जयेन गुप्तो जयन्मदे. श्रीशुकौवाच पृथक् पुरोहितस्त्वाष्टमहेन्द्रयानुगच्छते नारायणाख्यं वर्मा शृणु. श्रीविश्वरूपोवाच तौदाग्रिमाणिराजम्य सपवित्र उदग्मुख तुलसाकरन्यासा मन्त्राभ्यां वाक्यतः शुचि. नारायणमयं वर्मासन्नहेन्मया हरे पादयो जानिनो दुर्वो उदरे हृद्यतो रसि. मुखे शिरस्यानुपूर्व्यादयो ओङ्कारादीनि विन्यसेत्. ॐ नमो नारायणायेति बिभर्येमथाविव. करन्यासं ददकुल्या द्वादशाक्षरविद्यया प्रणवादियकारान्तं मङ्कुल्यं कुष्ठपर्वसु. दन्तधानोऽष्टगुणोऽष्टबाहु यदेषु मां रक्षतु मत्स्यमूर्ते. यादो गणेभ्यो वर्णस्य भाषान् सरेषु मायावळुवामनो व्यात्. त्रिविक्रमखेवद विश्वरूपा दुर्गेशव्याजे मुखादिषु प्रभो. पायां न शम्भोऽश्रयुधपालि विमुञ्चलो यस्य महाटहासं दिशो विनेदुर्नवदश्च गर्भा. रक्षतसो माधुर्यन्यकल्पा सदंशयो नीदहरो विराह. रामो त्रिगुणेश कविप्रवासे सलक्ष्मणो व्याघ्रदाग्रजोऽस्मान्. मामोग्रधर्मादखिलात् प्रमादात् नारायण पादुनरश्च हासात्. तत्तस्तयोगादशयोगनाथा पायान् पुणेश कपिलकर्मबन्धान्.